चरकसंहिता चिकित्सास्थानं तृतीयोऽध्यायः ज्वरचिकित्सितम्। अथातो ज्वरचिकित्सितं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। विज्वरै ज्वरसन्देहं पर्यपृच्छत् पुनर्वसुं विविक्ते शान्तमासीनमग्निवेशः कृताञ्जलिः। देहेन्द्रियमनस्तापी सर्वरोगाग्रजो बली ज्वरः प्रधानो रोगाणामुक्तो भगवता पुरा। तस्य प्राणिसपत्नस्य ध्रुवस्य प्रलयोदये प्रकृतिं च प्रवृत्तिं च प्रभावं कारणानि च पूर्वरूपमधिष्ठानं बलकालात्मलक्षणं व्यासतो विधिभेदाच्च पृथग्भिन्नस्य चाकृतिम्। लिङ्गमामस्य जीर्णस्य सौषधै च क्रियाक्रमं विमुञ्चतः प्रशान्तस्य चिह्नयच्च पृथक् पृथक्। ज्वरावसृष्टो रक्ष्यश्च यावत्कालं यतो यतः प्रशान्तः कारणैर्यैश्च पुनरावर्तते ज्वरः। याश्चापि पुनरावृत्तं क्रियाः प्रशमयन्ति तं जगद्धितार्थं तत्सर्वं भगवन् वक्तुमर्हसि। तदग्निवेशस्य वचो निशम्य गुरुरब्रवीत् ज्वराधिकारे यद्वाच्यं तत्सौम्य निखिलं शृणु। ज्वरो विकारो रोगश्च व्याधिरातङ्क एव च एकोऽर्थो नामपर्यायैर्विविधैरभिधीयते। तस्य प्रकृतिरुद्दिष्टा दोषाः शारीरमानसाः देहिनं न हि निर्दोषै ज्वरः समुपसेवते। क्षयस्तमो ज्वरः पाप्मा मृत्युश्चोक्तायमात्मकाः पञ्चत्वप्रत्ययान् नॄणां क्लिश्यतां स्वेन कर्मणा। इत्यस्य प्रकृतिः प्रोक्ता प्रवृत्तिस्तु परिग्रहात्। निदाने पूर्वमुद्दिष्टा रुद्रकोपाच्च दारुणात्। द्वितीये हि युगे शर्वमक्रोधव्रतमास्थितं दिव्यं सहस्रं वर्षाणामसुरा अभिदुद्रुवुः। तपोविघ्नाशनाः कर्तुं तपोविघ्नं महात्मनः पश्यन् समर्थश्चोपेक्षां चक्रे दक्षः प्रजापतिः। पुनर्माहेश्वरं भागं ध्रुवं दक्षः प्रजापतिः यज्ञे न कल्पयामास प्रोच्यमानः सुरैरपि। ऋचः पशुपतेर्याश्च शैव्य आहूतयश्च याः यज्ञसिद्धिप्रदास्ताभिर्हीनै चैव स इष्टवान्। अथोत्तीर्णव्रतो देवो बुद्ध्वा दक्षव्यतिक्रमं रुद्रो रौद्रं पुरस्कृत्य भावमात्मविदात्मनः। सृष्ट्वा ललाटे चक्षुर्वै दग्ध्वा तानसुरान् प्रभुः बालं क्रोधाग्निसन्तप्तमसृजत् सत्रनाशनम्। ततो यज्ञः स विध्वस्तो व्यथिताश्च दिवौकसः दाहव्यथापरीताश्च भ्रान्ता भूतगणादिशः। अथेश्वरं देवगणः सह सप्तर्षिभिर्विभुं तं ऋग्भिरस्तुवन् यावच्छैवे भावे शिवः स्थितः। शिवं शिवाय भूतानां स्थितं ज्ञात्वा कृताञ्जलिः भिया भस्मप्रहरणस्त्रिशिरा नवलोचनः। ज्वालामालाकुलो रौद्रो ह्रस्वजङ्घोदरः क्रमात् क्रोधाग्निरुक्तवान् देवमहं किं करवाणि ते। तमुवाचेश्वरः क्रोधै ज्वरो लोके भविष्यसि जन्मादौ निधने च त्वम् अपचारान्तरेषु च। सन्तापः सारुचिस्तृष्णा साङ्गमर्दो हृदि व्यथा ज्वरप्रभावो जन्मादौ निधने च महत्तमः। प्रकृतिश्च प्रवृत्तिश्च प्रभावश्च प्रदर्शितः निदाने कारणान्यष्टौ पूर्वोक्तानि विभागशः। आलस्यं नयने सास्रे जृम्भणं गौरवं क्रमः ज्वलनातपवायवम्बु भक्तिद्वेषावनिश्चितौ। अविपाकास्य वैरस्ये हानिश्च बलवर्णयोः
शीलवैकृतमल्पै च ज्वरलक्षणमग्रजम् केवलं समनस्कै च ज्वराधिष्ठानमुच्यते शरीरं बलकालस्तु निदाने सम्प्रदर्शितः ज्वरप्रत्यात्मिकल्लिङ्गं सन्तापो देहमानसः ज्वरेणाविशता भूतं न हि किञ्चिन्न तप्यते द्विविधो विधिभेदेन ज्वरः शारीरमानसः पुनश्च द्विविधो दृष्टः सौम्यश्चाग्नेय एव वा अन्तर्वेगो बहिर्वेगो द्विविधः पुनरुच्यते प्राकृतो वैकृतश्चैव साध्यश्चासाध्य एव च पुनः पञ्चविधो दृष्टो दोषकालबलाबलात् सन्ततः सततोऽन्येद्युस्तृतीयकचतुर्थकौ पुनराश्रयभेदेन धातूनां सप्तधामतः भिन्नः कारणभेदेन पुनरष्टविधो ज्वरः शारीरो जायते पूर्वं देहे मनसि मानसः वैचित्यमरतिर्ग्लानिर्मनसस्तापलक्षणम् इन्द्रियाणां च वैकृत्यै ज्ञेयं सन्तापलक्षणं वातपित्तात्मकः शीतमुष्णौ वातकफात्मकः इच्छत्युभयमेतत्तु ज्वरो व्यामिश्रलक्षणः योगवाहः परं वायुः संयोगादुभयार्थकृत् दाहकृत् तेजसा युक्तः शीतकृत् सोमसंश्रयात् अन्तर्दाहोऽधिकस्तृष्णा प्रलापः श्वसनं भ्रमः सन्ध्यस्तिशूलमस्वेदो दोषवर्चो विनिग्रहः अन्तर्वेगस्य लिङ्गानि ज्वरस्यैतानि लक्षयेत् सन्तापोऽभ्यधिको बाह्यस्तृष्णादीनां च मार्दवम् बहिर्वेगस्य लिङ्गानि सुखसाध्यत्वमेव च प्राकृतः सुखसाध्यस्तु वसन्तशरदुद्भवः उष्णमुष्णेन संवृद्धं पित्तं शरदि कुप्यति चितः शीते कफश्चैवं वसन्ते समुदीर्यते वर्षास्वम्लविपाकाभिरद्भिरोषधिभिस्तथा संचितं पित्तमुद्रिक्तं शरद्यादित्यतेजसा ज्वरं संजनयत्याशु तस्य चानुबलः कफः प्रकृत्यैव विसर्गस्य तत्र नानशनाद्भयम् अद्भिरोषधिभिश्चैव मधुराभिश्चितः कफः हेमन्ते सूर्यसन्तप्तः स वसन्ते प्रकुप्यति वसन्ते श्लेष्मणा तस्माज्ज्वरः समुपजायते आदानमध्ये तस्यापि वातपित्तं भवेदनु आदावन्ते च मध्ये च बुद्ध्वा दोषबलाबलम् शरद्वसन्तयोर्विद्वान् ज्वरस्य प्रतिकारयेत् कालप्रकृतिमुद्दिश्य निर्दिष्टः प्राकृतो ज्वरः प्रायेणानिलजो दुःखः कालेष्वन्येषु वैकृतः हेतवो विविधास्तस्य निदाने सम्प्रदर्शिताः बलवत्स्वल्पदोषेषु ज्वरः साध्योऽनुपद्रवः हेतुभिर्बहुभिर्जातो बलिभिर्बहुलक्षणः ज्वरः प्राणान्तकृद्यश्च शीघ्रमिन्द्रियनाशनः सप्ताहाद्वा द्वादशाहात्तथैव च सप्रलापभ्रमश्वासस्तीक्ष्णो हन्याज्ज्वरो नरम् ज्वरः क्षीणस्य शूनस्य गम्भीरो दैर्घरात्रिकः असाध्यो बलवान्यश्च केशसीमन्तकृज्ज्वरः स्रोतोभिर्विसृता दोषा गुरवो रसवाहिभिः सर्वदेहानुगाः स्तब्धा ज्वरं कुर्वन्ति सन्ततं दशाहं द्वादशाहं वा सप्ताहं वा सुदुःसहः स शीघ्रं शीघ्रकारित्वात् प्रशमय्याति हन्ति वा कालदूष्यप्रकृतिभिर्दोषस्तुल्यो हि सन्ततम् निष्प्रत्यनीकः कुरुते तस्माज्ज्ञेयः सुदुःसहः यथा धातूंस्तथा मूत्रं पुरीशै चानिलादयः युगपच्चानुपद्यन्ते नियमात् सन्तते ज्वरे सशुद्ध्या वाप्यशुद्ध्या वा
रसादीनामशेषतः। सप्ताहादिषु कालेषु प्रशमं याति हन्ति वा, यदा तु नातिशुध्यन्ति न वा शुध्यन्ति सर्वशः। द्वादशैते समुद्दिष्टाः सन्ततस्याश्रयास्तदा, विसर्गं द्वादशे कृत्वा दिवसे व्यक्तलक्षणम्। दुर्लभोपशमः कालं दीर्घमप्यनुवर्तते, इति बुद्ध्वा ज्वरं वैद्य उपक्रामेत्तु सन्ततम्। क्रियाक्रमविधौ युक्तः प्रायः प्रागपतर्पणैः, रक्तधात्वाश्रयः प्रायो दोषः सततकं ज्वरम्। सप्रत्यनीकः कुरुते कालवृद्धिक्षयात्मकम्, अहोरात्रे सततको द्वौ कालानुवर्तते। कालप्रकृतिदूष्याणां प्राप्यैवान्यतमाद् बलम्, अन्येद्युष्कै ज्वरं दोषो रुद्ध्वा मेदो वहाः सिराः। सप्रत्यनीको जनयत्येककालमहर्निशि, दोषोऽस्थिमज्जगः कुर्यात् तृतीयकचतुर्थकौ। गतिर्द्वेकान्तरान्येद्युर्दोषस्योक्तान्यथा परैः, अन्येद्युष्कै ज्वरं कुर्यादपि संश्रित्य शोणितम्। मांसस्रोतांस्यनुगतो जनयेत्तु तृतीयकम्, संश्रितो मेदसो मार्गं दोषश्चापि चतुर्थकम्। अन्येद्युष्कः प्रतिदिनं दिनं हत्वा तृतीयकः, दिनद्वयं यो विश्रम्य प्रत्येति स चतुर्थकः। अधिशेते यथा भूमिं बीजं काले च रोहति, अधिशेते तथा धातुं दोषः काले च कुप्यति। सवृद्धिं बलकालै च प्राप्य दोषस्तृतीयकम्, चतुर्थकै च कुरुते प्रत्यनीकबलक्षयात्। कृत्वा वेगं गतबलाः स्वे स्वे स्थाने व्यवस्थिताः, पुनर्विवृद्धाः स्वे काले ज्वरयन्ति नरं मलाः। कफपित्तात्रिकग्राही पृष्ठाद्वातकफात्मकः, वातपित्ताच्छिरोग्राही त्रिविधः स्यात् तृतीयकः। चतुर्थको दर्शयति प्रभावं द्विविधै ज्वरः, जङ्घाभ्यां श्लैष्मिकः पूर्वं शिरस्तोऽनिलसम्भवः। विषमज्वर एवान्यश्चतुर्थकविपर्ययः, त्रिविधो धातुरेकैको द्विधातुस्थः करोति यम्। प्रायशः सन्निपातेन दृष्टः पञ्चविधो ज्वरः, सन्निपाते तु यो भूयान् स दोषः परिकीर्तितः। ऋत्वहोरात्रदोषाणां मनसश्च बलाबलात्, कालमर्थवशाच्चैव ज्वरस्तन्तं प्रपद्यते। गुरुत्वं दैन्यमुद्वेगः सदनैश्चर्यरोचकौ, रसस्थिते बहिस्तापः साङ्गमर्दो विजृम्भणम्। रक्तोष्णाः पीडकास्तृष्णा सरक्तं स्ठीवनं मुहुः, दाहरागभ्रममदप्रलापा रक्तसंस्थिते। अन्तर्दाहः सतृन्मोहः सग्लानिः सृष्टविट्कता, दौर्गन्ध्यं गात्रविक्षेपो ज्वरे मांसस्थिते भवेत्। स्वेदस्तीव्रा पिपासा च प्रलापो वम्यभीक्ष्णशः, स्वगन्धस्यासहत्वं च मेदस्थे ग्लान्यरोचकौ। विरेकवमने चोभे सास्थिभेदं प्रकूजनं, विक्षेपणै च गात्राणां श्वासश्चास्थिगते ज्वरे। हिक्काश्वासस्तथा कासस्तमसश्चातिदर्शनं, मर्मच्छेदो बहिः शैत्यं दाहोऽन्तश्चैव मज्जगे। शुक्रस्थानगतः शुक्रमोक्षं कृत्वा विनाश्य च, प्राणं वायवग्निसोमैश्च सार्धं गच्छत्यसौ विभुः। रसरक्ताश्रितः साध्यो मेदो मांसगतश्च यः, अस्थिमज्जगतः कृच्छ्रः शुक्रस्थो नैव सिद्ध्यति। हेतुभिर्लक्षणैश्चोक्तः पूर्वमष्टविधो ज्वरः, समासेनोपदिष्टस्य व्यासतः शृणुलक्षणम्। शिरोरुक्पर्वणां भेदो दाहो रोम्णां प्रहर्षणं,
कण्ठास्य शोषो वमथुस्तृष्णा मूर्च्छा भ्रमो रुचिः स्वप्ननाशोऽतिवाग्जृम्भा वातपित्तज्वराकृतिः शीतको गौरवन्तन्द्रा स्थैमित्यं पर्वणाञ्चरुक् शिरोग्रहः प्रतिश्यायः कासः स्वेदाप्रवर्तनं सन्तापो मध्यवेगश्च वातश्लेष्मज्वराकृतिः मुहुर्दाहो मुहुःशीतं स्वेदस्तम्भो मुहुर्मुहुः मोहः कासो रुचिस्तृष्णा श्लेष्मपित्तप्रवर्तनं लिप्ततिक्तास्यता तन्द्रा श्लेष्मपित्तज्वराकृतिः इत्येते द्वन्द्वजाः प्रोक्ताः सन्निपातज उच्यते। सन्निपातज्वरस्योर्ध्वं त्रयोदशविधस्य हि प्राक्सूत्रितस्य वक्ष्यामि लक्षणं वै पृथक् पृथक् भ्रमः पिपासा दाहश्च गौरवं शिरसोऽतिरुक् वातपित्तोल्बणे विद्याल्लिङ्गं मन्दकफे ज्वरे शैत्यं कासो रुचिस्तन्द्रा पिपासा दाहरुग्व्यथाः वातश्लेष्मोल्बणे व्याधौ लिङ्गं पित्तावरे विदुः छर्दिः शैत्यं मुहुर्दाहस्तृष्णा मोहोऽस्थिवेदना मन्दवाते व्यवस्यन्ति लिङ्गं पित्तकफोल्बणे सन्ध्यस्थिशिरसः शूलं प्रलापो गौरवं भ्रमः वातोल्बणे स्याद्व्यनुगे तृष्णा कण्ठास्य शुष्कता रक्तविण्मूत्रता दाहः स्वेदस्तृड्बलसंक्षयः मूर्च्छा चेति त्रिदोषे स्याल्लिङ्गं पित्ते गरीयसि आलस्यारुचिरुल्लास दाहवम्यरतिभ्रमैः कफोल्बणं सन्निपातं तन्द्राकासेन चादिशेत् प्रतिश्याच्छर्दिरालस्यं तन्द्रारुच्यग्निमार्दवं हीनवाते पित्तमध्ये लिङ्गं श्लेष्माधिके मतं हारिद्रमूत्रनेत्रत्वं दाहस्तृष्णा भ्रमो रुचिः हीनवाते मध्यकफे लिङ्गं पित्ताधिके मतं शिरोरुग्वेपथुः श्वासः प्रलापश्छर्द्यरोचकौ हीनपित्ते मध्यकफे लिङ्गं स्यान्मारुताधिके शीतको गौरवन्तन्द्रा प्रलापोऽस्थिशिरोऽतिरुक् हीनपित्ते वातमध्ये लिङ्गं श्लेष्माधिके विदुः श्वासः कासः प्रतिश्यायो मुखशोषोऽतिपार्श्वरुक् कफहीने पित्तमध्ये लिङ्गं वाताधिके मतं वर्चोभेदोऽग्निदौर्बल्यं तृष्णा दाहो रुचिर्भ्रमः कफहीने वातमध्ये लिङ्गं पित्ताधिके विदुः सन्निपातज्वरस्योर्ध्वमतो वक्ष्यामि लक्षणं क्षणे दाहः क्षणे शीतमस्थि सन्धिशिरोरुजा सास्रावे कलुषे रक्ते निर्भुग्ने चापि दर्शने सस्वनौ सरुजौ कर्णौ कण्ठः शूकैरिवावृतः तन्द्रामोहः प्रलापश्च कासः श्वासो रुचिर्भ्रमः परिदग्धा खरस्पर्शा जिह्वा स्रस्ताङ्गता परम् ष्ठीवनं रक्तपित्तस्य कफेनोन्मिश्रितस्य च शिरसो लोठनं तृष्णा निद्रानाशो हृदि व्यथा स्वेदमूत्रपुरीषाणाय चिराद्दर्शनमल्पशः कृशत्वं नातिगात्राणां प्रततं कण्ठकूजनं कोठानां श्यावरक्तानां मण्डलानाय च दर्शनं मूकत्वं स्रोतसां पाको गुरुत्वमुदरस्य च चिरात्पाकश्च दोषाणां सन्निपातज्वराकृतिः दोषे विबद्धे नष्टेऽग्नौ सर्वसम्पूर्णलक्षणः सन्निपातज्वरो साध्यः कृच्छ्रसाध्यस्त्वतोऽन्यथा निदाने त्रिविधा प्रोक्ता या पृथक् जज्वराकृतिः संसर्गसन्निपातानां तया चोक्तं स्वलक्षणम् आगन्तुरष्टमो यस्तु स निर्दिष्टश्चतुर्विधः अभिघाताभिषङ्गाभ्यामभिचाराभिशापतः शस्त्रलोष्टकशाकाष्ठ मुष्ट्यरत्नितलद्विजैः तद्विधैश्च हते गात्रे ज्वरस्यादभिघातजः तत्राभिघातजे वायुः प्रायो रक्तं प्रदूषयन् सव्यथाशोफवैवर्ण्यं करोति सरुजैज्वरम् कामशोकभयक्रोधैरभिषक्तस्य यो ज्वरः सोऽभिषङ्गाज्वरो ज्ञेयो
यश्च भूताभिषङ्गजः कामशोकभयाद्वायुः क्रोधात् पित्तं त्रयो मलाः। भूताभिषङ्गात् कुप्यन्ति भूतसामान्यलक्षणाः भूताधिकारे व्याख्यातं तदष्टविधलक्षणम्। विषवृक्षानिलस्पर्शात् तथान्यैर्विषसम्भवैः अभिषक्तस्य चाप्याहुर्ज्वरमेकेऽभिषङ्गजम्। चिकित्सया विषज्ञैव सशमल्लभते नरः अभिचाराभिशापाभ्यां सिद्धानाय्यः प्रवर्तते। सन्निपातज्वरो घोरः स विज्ञेयः सुदुस्सहः सन्निपातज्वरस्योक्तं लिङ्गय्यत्तस्य तत्स्मृतम्। चित्तेन्द्रियशरीराणामर्तयोऽन्याश्च नैकशः प्रयोगं त्वभिचारस्य दृष्ट्वा शापस्य चैव हि। स्वयं श्रुत्वानुमानेन लक्ष्यते प्रशमेन वा वैविध्यादभिचारस्य शापस्य च तदात्मके। यथा कर्मप्रयोगेण लक्षणं स्यात् पृथग्विधं ध्याननिःश्वासबहुलं लिङ्गं कामज्वरे स्मृतम्। शोकजे बाष्पबहुलं त्रासप्रायं भयज्वरे क्रोधजे बहुसंरम्भं भूतावेशे त्वमानुषम्। मूर्च्छामोहमदग्लानि भूयिष्ठं विषसम्भवे केषाञ्चिदेषाल्लिङ्गानां सन्तापो जायते पुरः। पश्चात्तुल्यं तु केषाञ्चिदेषु कामज्वरादिषु कामादिजानामुद्दिष्टैज्वराणां यद्विशेषणम्। कामादिजानां रोगाणामन्येषामपि तत्स्मृतं मनस्यभिहते पूर्वं कामाद्यैर्न तथा बलम्। ज्वरः प्राप्नोति वाताद्यैर्देहो यावन्न दूष्यति देहे चाभिहते पूर्वं वाताद्यैर्न तथा बलम्। ज्वरः प्राप्नोति कामाद्यैर्मनो यावन्न दूष्यति ते पूर्वं केवलाः पश्चान्निजैर्व्यामिश्रलक्षणाः। हेत्वौषधविशिष्टाश्च भवन्त्यागन्तवो ज्वराः संसृष्टाः सन्निपतिताः पृथग्वा कुपितामलाः। रसाख्यं धातुमन्वेत्य पक्तिं स्थानान्निरस्य च स्वेन तेनोष्मणा चैव कृत्वा देहोष्मणो बलम्। स्रोतांसि रुद्ध्वा सम्प्राप्ताः केवलं देहमुल्बणाः सन्तापमधिकं देहे जनयन्ति नरस्तदा। भवत्यत्युष्णसर्वाङ्गो ज्वरितस्तेन चोच्यते स्रोतसां सन्निरुद्धत्वात् स्वेदन्नाधिगच्छति। स्वस्थानात् प्रच्युते चाग्नौ प्रायशस्तरुणे ज्वरे अरुचिश्चाविपाकश्च गुरुत्वमुदरस्य च हृदयस्याविशुद्धिश्च तन्द्राचालस्यमेव च ज्वरो विसर्गी बलवान् दोषाणामप्रवर्तनम्। लालाप्रसेकोर्हुल्लासः क्षुन्नासो विरसं मुखम् स्तब्धसुप्तगुरुत्वं च गात्राणां बहुमूत्रता। न विड्जीर्णा न च ग्लानिर्ज्वरस्यामस्य लक्षणम्। ज्वरवेगोऽधिकस्तृष्णा प्रलापः श्वसनं भ्रमः मलप्रवृत्तिरुत्क्लेशः पच्यमानस्य लक्षणम्। क्षुत्क्षामता लघुत्वं च गात्राणां ज्वरमार्दवम्। दोषप्रवृत्तिरष्टाहो निरामज्वरलक्षणम्। नवज्वरे दिवा स्वप्नस्नानाभ्यङ्गान्न मैथुनम्। क्रोधप्रवातव्यायामान् कषायांश्च विवर्जयेत्। ज्वरे लङ्घनमेवादावुपदिष्टं ऋते ज्वरात् क्षयानिलभयक्रोधकामशोकश्रमोद्भवात्। लङ्घनेन क्षयन्नीते दोषे सन्धुक्षिते नले विज्वरत्वं लघुत्वं च क्षुच्चैवास्योपजायते प्राणाविरोधिना चैनल्लङ्घनेनोपपादयेत्। बलाधिष्ठानमारोग्यं यदर्थोऽयं क्रियाक्रमः लङ्घनं स्वेदनं कालो यवाग्वस्तिक्तको रसः। पाचनान्यविपक्वानां दोषाणां तरुणे ज्वरे तृष्यते सलिलै चोष्णं दद्याद्वातकफज्वरे। मद्योत्थे पैत्तिके चाथ शीतलं तिक्तकैः श्रुतं दीपनं पाचनै चैव ज्वरघ्नमुभयं हि तत्। स्रोतसां शोधनं बल्यं रुचिस्वेदकरं शिवं
मुस्तपर्पटको क्षीरचन्दनोदीच्य नागरैः श्रुतशीतैः जलं दद्यात् पिपासाज्ज्वरशान्तये कफप्रधानान् उत्क्लिष्टान् दोषानामाशयस्थितान् बुद्ध्वा ज्वरकरान् काले वम्यानां वमनैर्हरेत् अनुपस्थितदोषाणां वमनं तरुणे ज्वरे हृद्रोगं श्वासमानाहं मोहं च जनयेद्भृशं सर्वदेहानुगाः सामा धातुस्था असुनिर्हराः दोषाः फलानाम् आमानां स्वरसा इव सात्ययाः ममितल्लङ्घितं काले यवागूभिरुपाचरेत् यथा स्वौषधसिद्धाभिर्मण्डपूर्वाभिरादितः यावज्ज्वरमृदुभावात् षडहं वा विचक्षणः तस्याग्निर्दीप्यते ताभिः समिद्भिरिव पावकः ताश्च भेषजसंयोगाल्लघुत्वाच्चाग्निदीपनाः वातमूत्रपुरीषाणां दोषाणाय चानुलोमनाः स्वेदनाय द्रवोष्णत्वात् द्रवत्वात् त्रुट्प्रशान्तये आहारभावात् प्राणाय सरत्वाल्लाघवाय च ज्वरज्ञो ज्वरसात्म्यत्वात् तस्मात् पेयाभिरादितः ज्वरानुपचरेत् धीमान् ऋते मद्यसमुत्थितात् मदात्यये मद्यनित्ये ग्रीष्मे पित्तकफाधिके ऊर्ध्वगे रक्तपित्ते च यवागूर्नहिता ज्वरे तत्र तर्पणमेवाग्रे प्रयोज्यल्लाजसक्तुभिः ज्वरापहैः फलरसैर्युक्तं समधुशर्करम् ततः सात्म्यबलापेक्षी भोजयेज्जीर्णतर्पणम् तनूनामुद्गयूषेण जाङ्गलानां रसेन वा अन्नकालेषु चाप्यस्मै विधेयं दन्तधावनम् योऽस्य वक्त्ररसस्तस्माद्विपरीतं प्रियं च यत् तदस्य मुखवैषद्यं प्रकाङ्क्षाय चान्नपानयोः धत्ते रसविशेषाणामभिज्ञत्वं करोति यत् विशोध्य द्रुमशाखाग्रैरास्यं प्रक्षाल्य चासकृत् मस्त्विक्षुरसमद्याद्यैर्यथाहारमवाप्नुयात् पाचनं शमनीयं वा कषायं पाययेद्भिषक् ज्वरितं षडहेतीते लघ्वन्न प्रतिभोजितम् स्तभ्यन्ते न विपच्यन्ते कुर्वन्ति विषमज्वरम् दोषाबद्धाः कषायेण स्तम्भित्वात् तरुणे ज्वरे न तु कल्पनमुद्दिश्य कषायः प्रतिषिध्यते यः कषायः स्यात् स वर्जस्तरुणज्वरे यूषैरम्लैरनम्लैर्वा जाङ्गलैर्वा रसैर्हितैः दशाहं यावदश्नीयाल्लघ्वन्नै ज्वरशान्तये अत ऊर्ध्वं कफे मन्दे वातपित्तोत्तरे ज्वरे परिपक्वेषु दोषेषु सर्पिष्पानै यथामृतं निर्दशाहमपि ज्ञात्वा कफोत्तरमलङ्घितम् न सर्पिः पाययेद्वैद्यः कषायैस्तमुपाचरेत् यावल्लघुत्वादशनं दद्यान्मांसरसेन च बलं ह्यलन्निग्रहाय दोषाणां बलकृच्च तत् दाहतृष्णापरीतस्य वातपित्तोत्तरै ज्वरम् बद्धप्रच्युतदोषं वा निरामं पयसा जयेत् क्रियाभिराभिः प्रशमन् न प्रयाति यदा ज्वरः अक्षीणबलमांसाग्नेः शमयेत्तं विरेचनैः ज्वरक्षीणस्य न हितं वमनं न विरेचनम् कामन्तु पयसा तस्य निरूहैर्वा हरेन्मलान् निरूहो बलमग्नी च विज्वरत्वं मुदं रुचिं परिपक्वेषु दोषेषु प्रयुक्तः शीघ्रमावहेत् पित्तं वा कफपित्तं वा पित्ताशयगतं हरेत् स्रंसनन् त्रीन्मलान् बस्तिर्हरेत् पक्वाशयस्थितान् ज्वरे पुराणे संक्षीणे कफपित्ते दृढाग्नये रूक्षबद्धपुरीषाय प्रदद्यादनुवासनम् गौरवे शिरसः शूले विबद्धेष्विन्द्रियेषु च जीर्णज्वरे रुचिकरं कुर्यान्मूर्धविरेचनम् अभ्यङ्गांश्च प्रदेहांश्च परिषेकावगाहने विभज्य शीतोष्णकृतं कुर्याज्जीर्णे ज्वरेभिषक् तैराशु प्रशमं याति बहिर्मार्गगतो ज्वरः
लभन्ते सुखमङ्गानि बलं वर्णश्च वर्धते धूपनायजनयोगैश्च यान्ति जीर्णज्वराः शमम् त्वङ्मात्रशेषा येषां च भवत्यागन्तुरन्वयः इति क्रियाक्रमः सिद्धो ज्वरघ्नः सम्प्रकाशितः येषां त्वेषक्रमस्तानि द्रव्याण्यूर्ध्वमतः शृणु रक्तशाल्यादयः शस्ताः पुराणाः षष्टिकैः सह यवाग्वोदनलाजार्थे ज्वरितानां ज्वरापहाः लाजपेयां सुखजरां पिप्पलीनागरैः श्रुतां पिबेज्वरी ज्वरहरां क्षुद्वानल्पाग्निरादितः अम्लाभिलाषी तामेव दाडिमाम्लां सनागरां सृष्टविट्पैत्तिको वाथ शीतां मधुयुतां पिबेत् पेयां वा रक्तशालीनां पार्श्वबस्तिशिरोरुजि स्वदंष्ट्राकण्टकारिभ्यां सिद्धां ज्वरहरां पिबेत् ज्वरातिसारी पेयां वा पिबेत् साम्लां श्रुतान् नरः पृश्निपर्णिबलाबिल्वनागरोत्पलधान्यकैः श्रुतां विदारिगन्धाद्यैर्दीपनीं स्वेदनीं नरः काशीश्वासी च हिक्की च यवागूञ् ज्वरितः पिबेत् विबद्धवर्चाः स यवां पिप्पल्यामलकैः श्रुतां सर्पिष्मतीं पिबेत् पेयां ज्वरी दोषानुलोमनीं कोष्ठे विबद्धे सरुजि पिबेत् पेयां श्रुतां ज्वरी मृद्वीका पिप्पलीमूलचव्यामलकनागरैः पिबेत् सबिल्वां पेयां वा ज्वरे सपरिकर्तिके बलावृक्षाम्लकोलाम्लकलशीधावनी श्रुताम् अस्वेदनिद्रस्तृष्णार्तः पिबेत् पेयां सशर्करां नागरामलकैः सिद्धां घृतभृष्टां ज्वरापहां मुद्गान् मसूरांश्चणकान् कुलत्थान् समकुष्टकान् यूषार्थे यूषसात्म्यानां ज्वरितानां प्रदापयेत् पटोलपत्रं सफलं कुलकं पापचेलिकं कर्कोटकं कठिल्लै च विद्याच्छाकै ज्वरे हितं लावान् कपिजलान् एणांश्चकोरानुपचक्रकान् कुरङ्गान् कालपुच्छांश्च हरिणान् पृषतां चशान् प्रदद्यान् मांससात्म्याय ज्वरिताय ज्वरापहान् ईषदम्लान् वा रसान् काले विचक्षणः कुक्कुटांश्च मयूरांश्च तित्तिरिक्रमै च वर्तकान् गुरूष्णत्वान्न शंसन्ति ज्वरे केचिच्चिकित्सकाः लङ्घनेनानिलबलै ज्वरे यद्यधिकं भवेत् विषङ्मात्राविकल्पज्ञो दद्यात्तानपि कालवित् घर्माम्बुचानुपानार्थं तृषिताय प्रदापयेत् मद्यं वा मद्यसात्म्याय यथा दोषं यथा बलम् गुरूष्णस्निग्धमधुरान् कषायांश्च नवज्वरे आहारान् दोषपक्त्यर्थं प्रायशः परिवर्जयेत् अन्नपानक्रमः सिद्धो ज्वरघ्नः सम्प्रकाशितः अत ऊर्ध्वं प्रवक्ष्यन्ते कषायाज्वरनाशनाः पाक्यं शीतकषायं वा मुस्तपर्पटकं पिबेत् सनागरं पर्पटकं पिबेद्वा सदुरालभं किराततिक्तकं मुस्तङ्गुडूचीं विश्वभेषजं पाठामुशीरं सोदीच्यं पिबेद्वा ज्वरशान्तये ज्वरघ्नादीपनाश्चैते कषाया दोषपाचनाः तृष्णारुचिप्रशमना मुखवैरस्य नाशनाः कलिङ्गकाः पटोलस्य पत्रं कटुकरोहिणी पटोलः सारिवामुस्तं पाठा कटुकरोहिणी निम्बः पटोलस्त्रिफला मृद्विका मुस्तवत्सकौ किराततिक्तममृता चन्दनं विश्वभेषजं गुडूच्चामलकं मुस्तम् अर्धश्लोकसमापनाः कषायाः शमयन्त्याशु पञ्चविधान् ज्वरान् सन्ततं सततान्येद्युस्तृतीयकचतुर्थकान् वत्सकारग्वधौ पाठां षड्ग्रन्थां कटुरोहिणीं मूर्वां सातिविषान् निम्बं पटोलं धन्वयासकं वचां मुस्तमुशीरै च मधुकं त्रिफलां बलां पाक्यं शीतकषायं वा पिबेज्वरहरन् नरः
मधुकमुस्तमृद्विका काश्मर्याणि परूषकं त्रायमाणामुशीरं च त्रिफलां कटुरोहिणीं पीत्वा निशिस्थितं जन्तुर्ज्वराच्छीघ्रं विमुच्यते जात्यामलकमुस्तानि तद्वद्धन्वयवासकम् विबद्धदोषो ज्वरितः कषायं सगुडं पिबेत् त्रिफलान् त्रायमाणाय च मृद्विकां कटुरोहिणीं पित्तश्लेष्महरस्त्वेष कषायो ह्यानुलोमिकः त्रिवृता शर्करायुक्तः पित्तश्लेष्मज्वरापहः बृहत्यौवत्सकं मुस्तं देवदारुमहौषधं कोलवल्ली च योगोऽयं सन्निपातज्वरापहः शटीपुष्करमूलै च व्याघ्री शृङ्गी दुरालभा गुडूची नागरं पाठा किरातं कटुरोहिणी एष शट्यादिको वर्गः सन्निपातज्वरापहः कासहृद्ग्रहपार्श्वार्तिश्वासतन्द्रासु शस्यते बृहत्यौ पौष्करं भार्गी शटी शृङ्गी दुरालभा वत्सकस्य च बीजानि पटोलं कटुरोहिणी बृहत्यादिर्गणः प्रोक्तः सन्निपातज्वरापहः कासादिषु च सर्वेषु दद्यात् सोपद्रवेषु च कषायाश्च यवाग्वश्च पिपासाज्वरनाशनाः निर्दिष्टा भेषजाध्याये भिषक्तानपि योजयेत् ज्वराः कषायैर्वमनैर्लङ्घनैर्लघुभोजनैः रूक्षस्य ये न शाम्यन्ति सर्पिस्तेषां भिषग्जितम् रूक्षन्तेजो ज्वरकरं तेजसा रूक्षितस्य च यः स्यादनुबलो धातुः स्नेहवध्य स चानिलः कषायाः सर्व एवैते सर्पिषा सह योजिताः प्रयोज्या ज्वरशान्त्यर्थमग्निसन्धुक्षणाः शिवाः पिप्पल्यश्चन्दनं मुस्तमुशीरं कटुरोहिणी कलिङ्गकास्तामलकी सारिवातिविषा स्थिरा द्राक्षामलकबिल्वानि त्रायमाणानि दिग्धिका सिद्धमेतैर्घृतं सद्यो जीर्णज्वरमपोहति क्षयङ्कासं शिरःशूलं पार्श्वशूलं हलीमकम् अंसाभितापमग्नी च विषमं सन्नियच्छति वासाङ्गुडूचीन् त्रिफलान् त्रायमाणां यवासकं पक्त्वा तेन कषायेण पयसा द्विगुणेन च पिप्पलीमुस्तमृद्विका चन्दनोत्पलनागरैः कल्कीकृतैश्च विपचेद्घृतैः जीर्णज्वरापहम् बलां श्वदंष्ट्रां बृहतीं कलसीं धावनीं स्थिरां निम्बं पर्पटकं मुस्तं त्रायमाणान् दुरालभाम् कृत्वा कषायं पेष्यार्थे दद्यात् तामलकीं शटीं द्राक्षां पुष्करमूलै च मेदामामलकानि च घृतं पयश्च तत्सिद्धं सर्पिर्ज्वरहरं परं क्षयकासशिरःशूलपार्श्वशूलांसतापनुत् ज्वरिभ्यो बहुदोषेभ्य ऊर्ध्वं चाधश्च बुद्धिमान् दद्यात् संशोधनं काले कल्पे यदुपदेक्ष्यते मदनं पिप्पलीभिर्वा कलिङ्गैर्मधुकेन वा युक्तमुष्णाम्बुना पेयं वमनैर्ज्वरशान्तये क्षौद्राम्बुना रसेनेक्षोरथवा लवणाम्बुना ज्वरे प्रच्छर्दनं शस्तं मद्यैर्वा तर्पणेन वा मृद्विकामलकानां वा रसं प्रस्कन्दनं पिबेत् रसमामलकानां वा घृतभृष्टैर्ज्वरापहम् लिह्याद्वा त्रैवृतैर्चूर्णं संयुक्तं मधुसर्पिषा पिबेद्वा क्षौद्रमावाप्य सघृतं त्रिफलारसम् आरग्वधं वा पयसा मृद्विकानां रसेन वा त्रिवृतान् त्रायमाणां वा पयसा ज्वरितः पिबेत् ज्वराद्विमुच्यते पीत्वा मृद्विकाभिः सहाभयां पयोनुपानमुष्णं वा पीत्वा द्राक्षारसन्नरः कासाच्छ्वासाच्छिरःशूलात् पार्श्वशूलाच्चिरज्वरात् मुच्यते ज्वरितः पीत्वा पैञ्चमूलीश्रुतं पयः एरण्डमूलोत्क्वथितैः ज्वरात् सपरिकर्तिकात् पयो विमुच्यते पीत्वा तद्वद्बिल्वशलाटुभिः
त्रिकण्टकबलाव्याघ्रीगुडनागरसाधितं वर्चोमूत्रविबन्धघ्नं शोफज्वरहरं पयः सनागरं समृद्वीकं सघृतक्षौद्रशर्करं श्रुतं पयः सखर्जूरं पिपासाज्वरनाशनम् चतुर्गुणेनाम्भसा वा श्रुतैज्वरहरं पयः धारोष्णं वा पयः सद्यो वातपित्तज्वरैर्जयेत् जीर्णज्वराणां सर्वेषां पयः प्रशमनं परं पेयन्तदुष्णं शीतं वा यथास्वं भेषजैः श्रुतं प्रयोजयेज्वरहरान् निरूहान् सानुवासनान् पक्वाशयगते दोषे वक्ष्यन्ते ये च सिद्धिषु पटोलारिष्टपत्राणि सोषीरश्चतुरङ्गुलः ह्रीबेरं रोहिणी तिक्ता श्वदंष्ट्रामदनानि च स्थिरा बला च तत्सर्वं पयस्यर्धोदके श्रुतं क्षीरावशेषं निर्यूहं संयुक्तं मधुसर्पिषा कल्कैर्मदनमुस्तानां पिप्पल्या मधुकस्य च वत्सकस्य च संयुक्तं बस्तिं दद्याज्वरापहम् शुद्धे मार्गे हृते दोषे विप्रसन्नेषु धातुषु गताङ्गशूलो लघ्वङ्गः सद्यो भवति विज्वरः आरग्वधमुशीरै च मदनस्य फलं तथा चतस्रः पर्णिनीश्चैव निर्यूहमुपकल्पयेत् प्रियङ्गुर्मदनं मुस्तं शताह्वा मधुयष्टिका कल्कः सर्पिर्गुडः क्षौद्रै ज्वरघ्नो बस्तिरुत्तमः गुडूचीन् त्रायमाणाय च चन्दनं मधुकं वृषं स्थिराम्बलां पृश्निपर्णीं मदनै चेति साधयेत् रसैजाङ्गलमांसस्य रसेन सहितं भिषक् पिप्पलीफलमुस्तानां कल्केन मधुकस्य च ईषत्सलवणैयुक्त्या निरूहं मधुसर्पिषा ज्वरप्रशमनं दद्यात् बलस्वेदरुचिप्रदम् जीवन्तीं मधुकं मेदां पिप्पलीं मदनं वचां ऋद्धिं रास्नां बलां विश्वं शतपुष्पां शतावरीं पिष्ट्वा क्षीरै जलं सर्पिस्तैलै च विपचेद्भिषक् आनुवासनिकं स्नेहमेतं विद्याज्वरापहम् पटोलपिचुमर्दाभ्यां गुडूच्या मधुकेन च मदनैश्च श्रुतः स्नेहो ज्वरघ्नमनुवासनम् चन्दनागुरुकाश्मर्य पटोलमधुकोत्पलैः सिद्धस्नेहो ज्वरहरः स्नेहबस्तिः प्रशस्यते यदुक्तं भेषजाध्याये विमाने रोगभेषजे शिरोविरेचनं कुर्याद्युक्तिज्ञस्तज्ज्वरापहम् यच्च नावनिकं तैलं याश्च प्राग्धूमवर्तयः मात्राशितीये निर्दिष्टाः प्रयोज्यास्ता ज्वरेष्वपि अभ्यङ्गांश्च प्रदेहांश्च परिषेकांश्च कारयेत् यथाभिलाषं शीतोष्णं विभज्य द्विविधै ज्वरम् सहस्रधौतं सर्पिर्वा तैलं वा चन्दनादिकं दाहज्वरप्रशमनं दद्यादभ्यञ्जनं भिषक् अथ चन्दनाद्यन्तैलमुपदेक्ष्यामः चन्दनभद्रश्रीकालानुसार्यकालीयक पद्मापद्मकोशीरसारिवा मधुक प्रपौण्डरीकनागपुष्पोदीच्य वन्यपद्मोत्पल नलिनकुमुद सौगन्धिकपुण्डरीकशतपत्रबिसमृणालशालूकशैवाल कशेरुकानन्ताकुशकाशेक्षुदर्भ शरनलशालिमूलजम्बुवेतस वानीरगुन्द्राककुभासनाश्वकर्णस्यन्दन वातपोथशालतालधवतिनिश खदिरकदरकदम्बकाश्मर्यफल सर्जप्लक्षवटकपीतनोदुम्बराश्वत्थ न्यग्रोधधातकी दूर्वेत्कटशृङ्गाटकमैजिष्ठा ज्योतिष्मती पुष्करबीजक्रौचादन बदरीकोविदारकदली संवर्तकारिष्टशतपर्वा शीतकुम्भिका शतावरी श्रीपर्णी श्रावणी महाश्रावणी रोहिणी शीतपाक्योदनपाकी कालाबला पयस्या विदारी जीवकर्षभकमेदा महामेदा मधुरसा ऋष्यप्रोक्ता तृणशून्यमोचरसाटरूषक बकुलकुटजपटोलनिम्बशाल्मली नारिकेल खर्जूरमृद्विका प्रियालप्रियङ्गु धन्वनात्मगुप्ता मधुकानामन्येषां च शीतवीर्याणां यथालाभमौषधानां कषायं कारयेत् तेन कषायेण
द्विगुणितपयसा तेषामेव च कल्केन कषायार्धमात्रं मृद्वग्निना साधयेत् तैलम्। एतत् तैलमभ्यङ्गात् सद्यो दाहज्वरमपनयति। एतैरेव चौषधैरश्लक्ष्णपिष्टैः सुशीतैः प्रदेहं कारयेत्। एतैरेव च श्रुतशीतं सलिलमवगाहपरिषेकार्थं प्रयुञ्जीत इति चन्दनाद्यं तैलम्। मध्वारनालक्षीरदधिघृतसलिलसेकावगाहाश्च सद्यो दाहज्वरमपनयन्ति शीतस्पर्शत्वात्। भवन्ति चात्र पौष्करेषु सुशीतेषु पद्मोत्पलदलेषु च कदलीनाय च पत्रेषु क्षौमेषु विमलेषु च चन्दनोदकशीतेषु शीते धारागृहेऽपि वा हिमाम्बुसिक्ते सदने दाहार्तः संविशेत् सुखम्। हेमशङ्खप्रवालानां मणीनां मौक्तिकस्य च चन्दनोदकशीतानां संस्पर्शानुरसान् स्पृशेत्। स्रग्भिर्नीलोत्पलैः पद्मैर्व्यजनैर्विविधैरपि शीतवातावहैर्व्यज्येच्चन्दनोदकवर्षिभिः। नद्यस्तडागाः पद्मिन्यो हृदाश्च विमलोदकाः अवगाहे हिता दाह तृष्णाग्लानिज्वरापहाः। प्रियाः प्रदक्षिणाचाराः प्रमदाश्चन्दनोक्षिताः सान्त्वयेयुः परैः कामैर्मणिमौक्तिकभूषणाः। शीतानि चान्नपानानि शीतान्युपवनानि च वायवश्चन्द्रपादाश्च शीतादाहज्वरापहाः। अथोष्णाभिप्रायिणाय ज्वरितानामभ्यङ्गादीनुपक्रमानुपदेक्ष्यामः। अगुरुकुष्ठतगरपत्रनलदशैलेयध्यामक हरेणुकास्थौणेयक क्षेमकैलावराङ्गदलपुरतमालपत्र भूतीकरोहिष सरलशल्लकी देवदार्वग्निमन्थ बिल्वस्योनाक काश्मर्यपाटला पुनर्नवा वृष्टिरकण्टकारी बृहती शालपर्णी पृश्निपर्णी माषपर्णी मुद्गपर्णी गोक्षुरकैरण्ड शोभाञ्जनक वरुणार्क चिरबिल्व तिल्वकशटी पुष्करमूल गण्डीरोरुबूक पत्तुराक्षीवाश्मान्तक शिग्रुमातुलुङ्गपीलुकमूलकपर्णी तिलपर्णी पीलुपर्णी मेषशृङ्गी हिंस्रादन्तशठ ऐरावतक भल्लातक आस्फोतकाण्डीरात्मजैकेशिका करैञ्जधान्यकाजमोद पृथ्वीका सुमुखसुरस कुठेरक कालमालक पर्णास क्षवक फणिज्झक भूस्तृण शृङ्गवेर पिप्पली सर्षपाश्वगन्धा रास्नारुहारोहा वचाबलातिबला गुडूची शतपुष्पा शीतवल्ली नाकुली गन्धनाकुली श्वेता ज्योतिष्मती चित्रकाध्यण्डाम्लचाङ्गेरी तिलबदरकुलत्थ माषाणामेवं विधानामन्येषां चोष्णवीर्याणां यथालाभमौषधानां कषायं कारयेत्। तेन कषायेण तेषामेव च कल्केन सुरासौवीरकतुषोदकमैरेयमेदक दधिमण्डारनालकट्वरप्रतिविनीतेन तैलपात्रं विपाचयेत्। तेन सुखोष्णेन तैलेनोष्णाभिप्रायिणै ज्वरितमभ्यञ्ज्यात् तथा शीतज्वरः प्रशाम्यति। एतैरेव चौषधैः श्लक्ष्णपिष्टैः सुखोष्णैः प्रदेहं कारयेत्। एतैरेव च श्रुतं सुखोष्णं सलिलमवगाहनार्थं परिषेकार्थं च प्रयुञ्जीत शीतज्वरप्रशमार्थम् इति अगुर्वाद्यं तैलम्। भवन्ति चात्र त्रयोदशविधः स्वेदः स्वेदाध्याये निदर्शितः मात्राकालविदा युक्तः स च शीतज्वरापहः। साकुटी तच्च शयनं तच्चावच्छादनै ज्वरम् शीतं प्रशमयन्त्याशु धूपाश्चागुरुजा घनाः। चारूपचितगात्र्यश्च तरुण्यो यौवनोष्मणा आश्लेषाच्छमयन्त्याशु प्रमदाः शिशिरज्वरम्
स्वेदनान्यन्नपानानि वातश्लेष्महराणि च शीतज्वरै जयन्त्याशु संसर्गबलयोजनात्। वातजे श्रमजे चैव पुराणे क्षतजे ज्वरे लङ्घनं न हितं विद्याच्छमनैस्तानुपाचरेत्। विक्षिप्यामाशयोष्माणै यस्माद् गत्वा रसनृणां ज्वरं कुर्वन्ति दोषास्तु हीयतेऽग्निबलं ततः। यथा प्रज्वलितो वह्निः स्थाल्यामिन्धनवानपि न पचत्योदनं सम्यगनिलप्रेरितो बहिः। पक्तिस्थानात् तथा दोषैरूष्मा क्षिप्तो बहिर्नृणां न पचत्यभ्यवहृतं कृच्छ्रात् पचति वा लघु। अतोऽग्निबलरक्षार्थं लङ्घनादिक्रमो हितः। सप्ताहेन हि पच्यन्ते सप्तधातुगता मलाः। निरामश्चाप्यतः प्रोक्तो ज्वरः प्रायोष्टमे हनि उदीर्णदोषस्त्वल्पाग्निरश्नन् गुरुविशेषतः। मुच्यते सहसा प्राणैश्चिरं क्लिश्यति वा नरः। एतस्मात् कारणाद्विद्वान् वातिकेऽप्यादितो ज्वरे। नातिगुर्वति वा स्निग्धं भोजयेत् सहसा नरं ज्वरे मारुतजे त्वादावनपेक्ष्यापि हि क्रमम्। कुर्यान्निरनुबन्धानामभ्यङ्गादीनुपक्रमान् पाययित्वा कषायै च भोजयेद्रसभोजनम्। जीर्णज्वरहरं कुर्यात् सर्वशश्चाप्युपक्रमम्। श्लेष्मलानामवातानाय ज्वरोऽनुष्णः कफाधिकः। परिपाकं न सप्ताहेनापि याति मृदूष्मणां तं क्रमेण यथोक्तेन लङ्घनाल्पाशनादिना। आदशाहमुपक्रम्य कषायाद्यैरुपाचरेत्। सामाये ये च कफजाः कफपित्तज्वराश्च ये लङ्घनं लङ्घनीयोक्तं तेषु कार्यं प्रति वमनैश्च विरेकैश्च बस्तिभिश्च यथाक्रमम्। ज्वरानुपचरेत् धीमान् कफपित्तानिलोद्भवान् संसृष्टान् सन्निपतितान् बुद्ध्वा तरतमैः समैः। ज्वरान् दोषक्रमापेक्षी यथोक्तैरौषधैर्जयेत् वर्धनेनैकदोषस्य क्षपणेनोच्छ्रितस्य वा। कफस्थानानुपूर्व्या वा सन्निपातज्वरै जयेत्। सन्निपातज्वरस्यान्ते कर्णमूले सुदारुणः। शोथः संजायते तेन कश्चिदेव प्रमुच्यते। रक्तावसेचनैः शीघ्रं सर्पिष्पानैश्च तैजयेत्। प्रदेहैः कफपित्तघ्नैर्नावनैः कवलग्रहैः शीतोष्णस्निग्धरूक्षाद्यैर्ज्वरो यस्य न शाम्यति। शाखानुसारी रक्तस्य सोवसेकात् प्रशाम्यति। विसर्पेणाभिघातेन यश्च विस्फोटकैर्ज्वरः। तत्रादौ सर्पिषः पानं कफपित्तोत्तरो न चेत् दौर्बल्याद्देहधातूनां ज्वरो जीर्णोऽनुवर्तते। बल्यैः सम्ब्रूहणैस्तस्मादाहारैस्तमुपाचरेत्। कर्मसाधारणैर्जह्यात् तृतीयकचतुर्थकौ। आगन्तुरनुबन्धो हि प्रायशो विषमज्वरे वातप्रधानं सर्पिर्भिर्बस्तिभिः सानुवासनैः। स्निग्धोष्णैरन्नपानैश्च शमयेद्विषमज्वरं विरेचनेन पयसा सर्पिषा संस्कृतेन च। विषमं तिक्तशीतैश्च ज्वरं पित्तोत्तरै जयेत्। वमनं पाचनं रूक्षमन्नपानं विलङ्घनम्। कषायोष्णै च विषमे ज्वरे शस्तं कफोत्तरे योगाः पराः प्रवक्ष्यन्ते विषमज्वरनाशनाः। प्रयोक्तव्यामतिमता दोषादीन् प्रविभज्यते। सुरासमण्डापानार्थे भक्ष्यार्थे चरणायुधः। तित्तिरिश्च मयूरश्च प्रयोज्या विषमज्वरे पिबेद्वा षट्फलं सर्पिरभयां वा प्रयोजयेत्। त्रिफलायाः कषायं वा गुडूच्या रसमेव वा नीलिनीमजगन्धां च त्रिवृतां कटुरोहिणीं। पिबेज्वरागमे युक्त्या स्नेहस्वेदोपपादितः सर्पिषो महतीं मात्रां पीत्वा वा छर्दयेत् पुनः। उपयुञ्जान्नपानं वा
प्रभूतं पुनरुल्लिखेत्। सान्नं मद्यं प्रभूतं वा पीत्वा स्वप्याज्वरागमे। आस्थापनय्यापनं वा कारयेद्विषमज्वरे। पयसा वृषदंशस्य शकृद्वा तदः पिबेत्। वृषस्य दधिमण्डेन सुरया वा ससैन्धवं। पिप्पल्यास्त्रिफलायाश्च दध्नस्तक्रस्य सर्पिषः। पञ्चगव्यस्य पयसः प्रयोगो विषमज्वरे। रसोनस्य सतैलस्य प्राग्भक्तमुपसेवनम्। मेद्यानामुष्णवीर्याणामामिषाणां च भक्षणं। हिङ्गुतुल्या तु वैयाघ्री वसा नस्यं ससैन्धवा। पुराणसर्पिः सिंहस्य वसा तद्वत् ससैन्धवा। सैन्धवं पिप्पलीनां च तण्डुलाः समनःशिलाः। नेत्राञ्जनं तैलपिष्टं शस्यते विषमज्वरे। पलङ्कषा निम्बपत्रं वचा कुष्ठं हरीतकी। सर्षपाः सयवाः सर्पिर्धूपनैज्वरनाशनं। ये धूमा धूपनैयच्च नावनै चाञ्जनै च यत्। मनोविकारे निर्दिष्टं कार्यं तद्विषमज्वरे। मणीनामौषधीनां च मङ्गल्यानां विषस्य च। धारणादगदानां च सेवनान्न भवेज्वरः। सोमं सानुचरन् देवं समातृगणमीश्वरम्। पूजयन् प्रयतः शीघ्रं मुच्यते विषमज्वरात्। विष्णुं सहस्रमूर्धानै चराचरपतिं विभुम्। स्तुवन्नाम सहस्रेण ज्वरान् सर्वान् अपोहति। ब्रह्माणमश्विनाविन्द्रं हुतभक्षं हिमाचलम्। गङ्गां मरुद्गणांश्चेष्ट्या पूजयै जयति ज्वरान्। भक्त्या मातुः पितुश्चैव गुरूणां पूजनेन च। ब्रह्मचर्येण तपसा सत्येन नियमेन च। जपहोमप्रदानेन वेदानां श्रवणेन च। ज्वराद्विमुच्यते शीघ्रं साधूनां दर्शनेन च। ज्वरे रसस्थे वमनमुपवासै च कारयेत्। सेकप्रदेहौ रक्तस्थे तथा संशमनानि च। विरेचनं सोपवासं मांसमेधः स्थिते हितम्। अस्थिमज्जगते देया निरूहाः सानुवासनाः। शापाभिचाराद्भूतानामभिषङ्गाच्च यो ज्वरः। दैवव्यपाश्रयन् तत्र सर्वमौषधमिष्यते। अभिघातज्वरो नश्येत् पानाभ्यङ्गेन सर्पिषः। रक्तावसेकैर्मद्यैश्च सात्म्यैर्मांसरसौदनैः। सानाहो मद्यसात्म्यानां मदिरारसभोजनैः। क्षतानां व्रणितानां च क्षतव्रणचिकित्सया। आश्वासेनेष्टलाभेन वायोः प्रशमनेन च। हर्षणैश्च शमं यान्ति कामशोकभयज्वराः। काम्यैरर्थैर्मनोज्ञैश्च पित्तघ्नैश्चाप्युपक्रमैः। सद्वाक्यैश्च शमं याति ज्वरः क्रोधसमुत्थितः। कामात् क्रोधज्वरो नाशं क्रोधात् कामसमुद्भवः। याति ताभ्यामुभाभ्यां च भयशोकसमुत्थितः। ज्वरस्य वेगं कालै च चिन्तयै ज्वर्यते तु यः। तस्येष्टैस्तु विचित्रैश्च विषयैर्नाशयेत् स्मृतिम्। ज्वरप्रमोक्षे पुरुषः कूजन् वमति चेष्टते। श्वसन् विवर्णः स्विन्नाङ्गो वेपते लीयते मुहुः। प्रलपत्युष्णसर्वाङ्गः शीताङ्गश्च भवत्यपि। विसञ्ज्ञो ज्वरवेगार्तः सक्रोध इव वीक्ष्यते। सदोषशब्दैः च शकृद्द्रवं स्रवति वेगवत्। लिङ्गान्येतानि जानीयात् ज्वरमोक्षे विचक्षणः। बहुदोषस्य बलवान् प्रायेणाभिनवो ज्वरः। सत्क्रिया दोषपक्त्या चेद्विमुञ्चति सुदारुणम्। कृत्वा दोषवशाद्वेगं क्रमादुपरमन्ति ये। तेषामदारुणो मोक्षो ज्वराणां चिरकारिणाम्। विगतक्लमसन्तापमव्यथं विमलेन्द्रियं। युक्तं प्रकृतिसत्त्वेन विद्यात् पुरुषमज्वरम्।
सज्वरो ज्वरमुक्तश्च विदाहीनि गुरूणि च असात्म्यान्यन्नपानानि विरुद्धानि च वर्जयेत्। व्यवायमतिचेष्टाश्च स्नानमत्यशनानि च तथा ज्वरः शमं याति प्रशान्तो जायते न च। व्यायामै च व्यवायै च स्नानै चङ्क्रमणानि च ज्वरमुक्तो न सेवेत यावन्न बलवान् भवेत्। असंजातबलो यस्तु ज्वरमुक्तो निषेवते वर्ज्यमेतन्नरस्तस्य पुनरावर्तते ज्वरः। दुर्हृतेषु च दोषेषु यस्य वा विनिवर्तते स्वल्पेनाप्यपचारेण तस्य व्यावर्तते पुनः। चिरकालपरिक्लिष्टं दुर्बलं हीनतेजसम् अचिरेणैव कालेन स हन्ति पुनरागतः। अथवापि परीपाकं धातुष्वेव क्रमान्मलाः यान्ति ज्वरमकुर्वन्तस्ते तथाप्यपकुर्वते। दीनतां श्वयथुं ग्लानिं पाण्डुतान्नान्नकामतां कण्डूरुत्कोठपीडकाः कुर्वन्त्यग्ने च ते मृदुम्। एवमन्येऽपि च गदा व्यावर्तन्ते पुनर्गताः अनिर्घातेन दोषाणामल्पैरप्यहितैर्नृणाम्। निर्वृत्तेऽपि ज्वरे तस्माद्यथावस्थं यथा बलम् यथा प्राणं हरेद्दोषं प्रयोगैर्वा शमं नयेत्। मृदुभिः शोधनैः शुद्धिर्यापना बस्तयो हिताः हिताश्च लघवो यूषा जाङ्गलामिषजा रसाः। अभ्यङ्गोद्वर्तनस्नानधूपनान्यैजनानि च हितानि पुनरावृत्ते ज्वरे तिक्तघृतानि च। गुर्व्यभिष्यन्द्यसात्म्यानां भोजनात् पुनरागते लङ्घनोष्णोपचारादिः क्रमः कार्यश्च पूर्ववत्। किराततिक्तकं तिक्ता मुस्तं पर्पटकोऽमृता घ्नन्ति पीतानि चाभ्यासात् पुनरावर्तकै ज्वरम्। तस्यां ज्वरितानां विचक्षणः ज्वरक्रियाक्रमापेक्षी कुर्यात् तत्तच्चिकित्सितम्। रोगराट् सर्वभूतानाम् अन्तकृद्दारुणोज्वरः तस्माद्विशेषतस्तस्य यतेतप्रशमेऽभिषक्। तत्र श्लोकः यथाक्रमै यथा प्रश्नमुक्तै ज्वरचिकित्सितम् आत्रेयेणाग्निवेशाय भूतानां हितकाम्यया। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सितस्थाने ज्वरचिकित्सितं नाम तृतीयोऽध्यायः।